इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्द झा आदौ मुख्य वार्ताः प्रधानमन्त्री नरेन्द्र मोदी अवादीत् यत् अखिलम् अपि विश्वम् कोरोनानन्तरं समाह्वानानि सम्मुखीकर्तुम् अवसरानुरूपम् आत्मानं परिवर्तयितुं च सन्नद्धं स्यात्। बिहार विधानसभा निर्वाचनानां तृतीयाय अन्तिमाय च चरणाय मतदानानि अद्य। देशे कोविड रोगिणां स्वस्थतायाः प्रतिशतता प्रवर्ध्य सम्प्रति प्रायः द्विनवतिमिता। वन रैंक वन पेंशन योजनान्तर्गतं रक्षाकर्मिभ्यः प्रायः द्विचत्वारिंशत् सहस्र कोटि रूप्यकात्मको राशिः वितरितः। अपि च आईपीएल क्रिकेट स्पर्धा मालिकायां गतरात्रौ समायोजिते द्वन्द्वे सनराइजर्स हैदराबाद दलेन रॉयल चैलेंजर्स बेंगलुरु दलं षड्भिः क्रीडकैः पराजितम्। वार्ताः विशदीकृत्य प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् कोविड ऊनविंशति महामारी द्वितीय विश्वयुद्धम् इव एका इतिहास परिवर्तन कारणी घटना भविष्यति। गतवासरे इटली देशीय प्रधानमन्त्रिणा ज्युसेप्पे कोन्ते वर्येण समं दृश्य श्रव्य संवाद तन्त्र माध्यमेन द्विपाक्षिक शिखरोपवेशनावधौ सम्भाषणक्रमे असौ अवादीत् यत् अखिलमपि विश्वं कोरोना कालानन्तरं आत्मानं परिवर्तयितुं सन्नद्धं भवेत्। कोविड कारणात् इटल्यां संजात क्षतिम् अभिलक्ष्य श्रीमता मोदिना गभीरः शोकः प्रकाशितः। तेनाशा प्रकाशिता यत् महामार्याः समाप्तेरनन्तरं स्थितिः भद्रतरा भविष्यति। विदेशमन्त्रालये यूरोप पश्चिमीय क्षेत्रयोः संयुक्त सचिवेन सन्दीप चक्रवर्तिना विज्ञापितं यत् विगत वर्षत्रये उभयोः नेत्रोः मध्ये इदं पञ्चमं सम्भाषणोपवेशनं वर्तते। तेनोक्तं यत् उपवेशनावधौ नैके पारस्परिक हित विषयाः परिचर्चिताः, नैकानि सन्धिपत्राणि च हस्ताक्षरैः प्रमाणीकृतानि। बिहार विधानसभा निर्वाचनानां तृतीयाय अन्तिमाय च चरणाय सर्वाः सज्जाः प्रकल्पिताः सन्ति। चरणेऽस्मिन् पञ्चदश जनपदेषु व्यापृतेषु किशनगंज कटिहार मधेपुरा सुपौलादिषु अष्टसप्तति संख्याकेषु निर्वाचन क्षेत्रेषु अद्य मतदानं भविष्यति। एतदतिरिच्य वाल्मीकिनगर संसदीयासनाय उपनिर्वाचनं भवति। एतदर्थमपि अद्यैव मतदानं भविष्यति। अस्मै लोकसभासनाय सप्त प्रत्याशिनः नैर्वाचनिक स्पर्धांगणे विद्यन्ते। बिहार विधानसभा निर्वाचनानाम् अन्तिमेऽस्मिन् चरणे प्रायः पञ्चत्रिंशल्लक्षाधिक द्विकोटिमिताः मतदातारः, दशोत्तरैकशतं महिलाः समेत्य चतुरधिक द्विशतोत्तरैकसहस्रस्य प्रत्याशिनां राजनैतिक भाग्य निर्णयं विधास्यन्ति। मतदानकृत्यं सामान्यतः प्रातः सप्तवादनात् सायं षड्वादन पर्यन्तं प्रवर्तिष्यते। अपर मुख्य निर्वाचनाधिकारी संजय कुमार सिंहः समसूचयत् यत् नक्सलोग्रवाद प्रभावित क्षेत्रेषु सुष्ठुतया मतदान कृत्य सम्पादनाय अतिरिक्ताः सुरक्षा व्यवस्थाः प्रकल्पिताः सन्ति। इदानीम् आकाशवाण्याः कस्यचन विशिष्ट कार्यक्रमस्य विषये आवश्यकी सूचना। संस्कृत जगत सम्बद्धैः विभिन्न क्रियाकलापैः संवलितः सहृदयानां मनोविनोदकरः विशिष्ट कार्यक्रमः संस्कृत साप्ताहिकी सम्प्रति आकाशवाण्याः एफएम गोल्ड प्रवाहिकातः प्रति शनिवासरं पूर्वाह्णे विंशति कलोत्तरैकादशवादनात् प्रसार्यते। अस्यैव पुनः प्रसारणं तदग्रिमे प्रति रविवासरेऽपि तस्मिन्नेव काले श्रोतृभिः कर्णरसायनी कर्तुं शक्यते। देशे कोविड रोगिणां स्वस्थतायाः प्रतिशतता प्रवर्ध्य सम्प्रति 92.32 जातास्ति। विगते अहोरात्रावधौ 45,000+ रोगिणः स्वस्थीभूताः। देशे कोविड रोगात् विमुक्तानां जनानां संख्या समेध्य प्रायः 65,777,00,000 संवृत्तास्ति। अपरतः देशे विगते अहोरात्रावधौ 38,600+47,000 नूतनानि प्रकरणानि समक्षमायातानि। सम्प्रति भारते कोरोना मृत्युमितिः 1.49 वर्तते। प्रशासनं ब्रूते यत् वन रैंक वन पेंशन योजनान्तर्गतम् अधुनावधि प्रायः 44,700+47,000 रूप्यकात्मकः राशिः रक्षाकर्मिभ्यः प्रदत्तः। आईपीएल क्रिकेट स्पर्धा मालिकायां गतरात्रौ समायोजिते द्वन्द्वे सनराइजर्स हैदराबाद दलेन रॉयल चैलेंजर्स बेंगलुरु दलं षड्भिः क्रीडकैः पराजितम्। इति वार्ताः।